Most powerful Shri Rama Stotram, Aapaduddharaka Rama Stotram. आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम्। आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम्। आर्तानामर्तिहन्तारं पीतनां पीतिनाशनं द्विषदां कालदण्डं तं रामचन्द्रं नमाम्यहम्। आर्तानामार्तिहन्तारं पीतनां पीतिनाशनं द्विषदां कालदण्डं तं रामचन्द्रं नमाम्यहम्। अग्रतः पृष्ठतश्चैव पार्श्वतश्च महाबलौ आकर्णपूर्णधन्वानौ रक्षेतां रामलक्ष्मणौ। सन्नत्तः कवची खड्गी चापबाणधरो युवा कच्छन्ममाक्रतो नित्यं रामपादुश लक्ष्मणः। नमः कोदण्डहस्ताय सन्धीकृतशराय च खण्डिताखिलदैत्याय रामायापन्निवारिणे रामाय रामभद्राय रामचन्द्राय वेदसे रघुनाथाय नाथाय सीतायाः पदये नमः। अच्युतानन्द गोविन्द नामोच्चारणभेषजात् नश्यन्ति सकला रोगा सत्यं सत्यं वदाम्यहम्। अच्युतानन्द गोविन्द विष्णो नारायणामृत रोगान्मे नाशयाशेषानासु तन्वन्तरे हरे। अच्युतानन्द गोविन्द विष्णो तन्वन्तरे हरे। वासुदेव किलान्यस्य रोगान्नाशय नाशय अच्युतानन्द गोविन्द विष्णो तन्वन्तरे हरे। वासुदेवाखिलान्यस्य रोगान्नाशय नाशय। यज्ञे साच्युत गोविन्द माधवानन्द केशव कृष्ण विष्णो ऋषिकेश वासुदेव नमोऽस्तु ते। श्रीकृष्ण विष्णु मृहरे मुरारे प्रत्युम्न सङ्कर्षण वासुदेवा अजानिरुत्ताम्लविश्वरूप त्वं वाहिनः सर्वभयादजस्रम्। अच्युतानन्द गोविन्द सच्चिदानन्द शाश्वत मच्चेतो रमतां नित्यं तव चारुचरणाम्बुजे। हरे राम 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 हरे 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 कृष्ण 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 हरे हरे। जले विष्णुस्थले विष्णु विष्णुरागासमुच्यते स्थावरं जङ्गमं विष्णु सर्वं विष्णुमयं जगत्। जले विष्णुस्थले विष्णु विष्णुरागाशमुच्यते स्थावरं जङ्गमं विष्णु सर्वं विष्णुमयं जगत्। सर्वधर्मान् परित्यज्य मामेकं शरणं व्रज अहं त्वां सर्वपापेभ्यो मोक्षयिष्यामि मा शुचः। सत्यं सत्यं पुनः सत्यम् उत्थृत्य भुजमुच्यते वेदाशास्त्रं परं नास्ति न दैवं केशवात् परम्। शरीरे जर्जरीभूते व्याधिग्रस्ते कलेबरे औषधं जाह्नवीतोऽयं वैद्यो नारायणो हरि। आलोट्य सर्वशास्त्राणि विचार्य च पुनः पुनः इतमेकं सुनिष्पन्तं ध्येयो नारायणो हरिः। कायेन वाच मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृते स्वभावात् करोमि यद्यत् सकलं परस्मै नारायणायेति समर्पयामि। यदक्षरपदभ्रष्टं मात्राहीनं तु यद्भवेत् तत्सर्वं क्षम्यतां देव नारायण नमोऽस्तु ते। विसर्गबन्धुमात्राणि पदपादाक्षराणि स न्यूनानि चातिरिक्तानि क्षमस्व पुरुषोत्तम। अन्यथा शरणं नास्ति त्वमेव शरणं मम तस्मात् कारुण्यभावेन रक्ष रक्ष जनार्दना।